गुडाकेशः परन्तपः गुडाकेशः परन्तपः न योत्स्य इति गोविंदం యోత్స్య తర్వాత గ్యాప్ ఇచ్చి ఇతి అని చెప్పాలండి నయోత్స్య ఇతి గోవిందం నయోత్స్య ఇతి గోవిందం నయోత్స్య ఇతి గోవిందం ఉక్త్వా తూష్ణీం బభూవః తూష్ణీం షా కింద అనావత్తు उक्त्वा तूष्णीं बभूवः उक्त्वा तूष्णीं बभूवः उक्त्वा तूष्णीं बभूवः एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः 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 ఏవముక్త్వా హృషీకేశం ఒక నిమిషం అండి ఇక్కడ ఏవ గొంతులోంచి రావాలి అచ్చులు పలికేటప్పుడు ఆ ఆ ఈ ఇలాంటివి ఏవ ముక్త్వా అని వయ్యి విఏ అలాంటి సౌండ్ రాకూడదు వయ్యి అన్న సౌండ్ రాకూడదు చూసుకోండి ఏవ ముక్త్వా హృషీకేశం గుడాకేశః పరంతపః నయోత్స్య ఇతి గోవిందం ఉక్త్వా తూష్ణీం బభూవః एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः जय गुरुदत्त।